नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में आपने लकारों के बारे में सीखा। अब आप इस पाठ में लट लकार का प्रयोग किस प्रकार करना है, ये जानकारी विस्तार से प्राप्त करेंगे। नमस्कारः। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं लकाराणां विषये ज्ञातवन्तः। कति लकाराः सन्ति? 10 लकाराः सन्ति। उत्तमम्। ते के 10 लकाराः? लट्, लिट्, लुट्, लृट्, लेट्, लोट्, लङ्, लिङ्, लुङ्, लिङ्, लुङ्। समीचीनम्। एवं 10 लकाराः सन्ति। तत्र प्रथमः लकारः अस्ति लट् लकारः। लट् लकारः कस्मिन् अर्थे प्रयुक्तः भवति? वर्तमानार्थे प्रयुक्तः भवति। बहु समीचीनम्। इदानीं कानिचन वाक्यानि वदामि। बालकः पाठं पठति। सः विषयं जानाति। मूर्खः आसन्दे उपविशति। बालकौ पुस्तकं पठतः। एतेषु वाक्येषु लट् लकारः प्रयुक्तः अस्ति। प्रतिलकारं 3 पुरुषाः 3 वचनानि भवन्ति। इदानीम् अहम् एकस्य धातोः पुरुषत्रयं वचनत्रयं क्रमशः लिखामि। पठति इत्यत्र कः धातुः? पठ् धातुः। पठ् धातोः रूपाणि अहं लिखामि। पठति, पठतः, पठन्ति। पठसि, पठथः, पठथ। पठामि, पठावः, पठामः। अत्र प्रथमा पंक्तिः प्रथम पुरुषे अस्ति। द्वितीया पंक्तिः मध्यम पुरुषे अस्ति। तृतीया पंक्तिः उत्तम पुरुषे अस्ति। पुनः एकवचनं, द्विवचनं, बहुवचनं। पठति, पठतः, पठन्ति प्रथम पुरुष रूपाणि। पठसि, पठथः, पठथ मध्यम पुरुष रूपाणि। पठामि, पठावः, पठामः उत्तम पुरुष रूपाणि। एवं पठ धातोः रूपाणि सन्ति। एतेषां व्यवहारे उपयोगः कथम् इति वदामि। बालकः पुस्तकं पठति। बालकौ पुस्तकं पठतः। बालकाः पुस्तकं पठन्ति। त्वं पुस्तकं पठसि। युवां पुस्तकं पठथः। यूयं पुस्तकं पठथ। अहं पुस्तकं पठामि। आवां पुस्तकं पठावः। वयं पुस्तकं पठामः। एवं पठ धातोः वयं पुरुषत्रये वचनत्रये च वाक्यं श्रुतवन्तः। पठ धातु के 9 रूपों का प्रयोग अभी आपने देखा। इसी तरह दूसरी धातुओं का भी प्रयोग होता है। एवमेव
विभिन्नानां धातूनामपि वाक्यानि वयं वक्तुं शक्नुमः। भवती क्रीडधातोः प्रथमपुरुषे वाक्यानि वदति वा? अस्तु वदामि। वदतु। सः क्रीडाङ्गणे क्रीडति, तौ क्रीडाङ्गणे क्रीडतः, ते क्रीडाङ्गणे क्रीडन्ति। बहु उत्तमं। भवती क्रीडधातोः मध्यमपुरुषे वाक्यानि वदति वा? अस्तु वदामि। वदतु। त्वं क्रीडाङ्गणे क्रीडसि, युवां क्रीडाङ्गणे क्रीडथः, यूयं क्रीडाङ्गणे क्रीडथ। बहु समीचीनं। भवती वदतु। अहं क्रीडाङ्गणे क्रीडामि, आवां क्रीडाङ्गणे क्रीडावः, वयं क्रीडाङ्गणे क्रीडामः। उत्तमम्। इदानीं विभिन्नानां धातूनां विभिन्नानि वाक्यानि वदामः, परन्तु लट् लकारे एव वाक्यानि भवेयुः। वदन्ति वा? अस्तु वदामः। भवती एकं वाक्यं वदतु। अहं क्रीडाङ्गणे क्रीडामि, आवां क्रीडाङ्गणे क्रीडावः, वयं क्रीडाङ्गणे क्रीडामः। उत्तमम्। एवमेव विभिन्नानां धातूनाम् उपयोगं कृत्वा वाक्यानि वदन्ति वा? भवती वदतु। वयं गीतं गायामः, आवां पाठशालां गच्छावः। उत्तमं। भवती वदतु। सा उद्यानवने चलति, अहं चित्रं लिखामि, आपणिकः फलं ददाति, अहं वस्त्रं प्रक्षालयामि, त्वं पाकं पचसि, अहं पुष्पम् उत्पाटयामि। एतेषां धातूनां रूपाणि सरलानि सन्ति। पुनः केचन धातवः सन्ति, तेषां रूपाणि विशिष्टानि सन्ति। यथा करोति, जानाति, शृणोति, क्रीणाति, ददाति, शक्नोति। एतेषां धातूनां रूपाणि विशिष्टानि सन्ति। अतः प्रयोगसमये जागरूकता आवश्यकी। यथा करोति, एतस्य एकवचने, द्विवचने, बहुवचने रूपाणि विभिन्नानि सन्ति। बालकः कार्यं करोति, बालकाः कार्यं कुर्वन्ति। एवमेव जानाति, सः विषयं जानाति, ते विषयं जानन्ति। शृणोति, अहं वाक्यं शृणोमि, वयं वाक्यं शृणुमः। क्रीणाति, एतस्य प्रयोगः सः वस्तु क्रीणाति, एते वस्तु क्रीणन्ति। ददाति, बहु उपयोगकरः शब्दः, परन्तु प्रयोगेपि बहु जागरूकता अपेक्षिता। बालकः फलं ददाति, बालकाः फलं ददति। अहं पुष्पं ददामि, वयं पुष्पं दद्मः। एवम् अत्यन्तं विशिष्टम् अस्ति। एवमेव शक्नोति, सः कार्यं कर्तुं शक्नोति, ते कार्यं कर्तुं शक्नुवन्ति। अहं कार्यं कर्तुं शक्नोमि, वयं कार्यं कर्तुं शक्नुमः। एवमेव अन्यः एकः धातुः अस्ति
रोदिति एतस्य वाक्यानि बालिका रोदिति बालिकाः रुदन्ति अहं रोदिमि वयं रुदिमः एवं एतेषां प्रयोगे जागरूकता अपेक्षिता यतो हि विशिष्टानि रूपाणि एतानि ज्ञातं वा कृ श्रु दा आदि धातुओं के रूप में थोड़ा विशेष है। इनका प्रयोग सावधानी से करना चाहिए। वयं कार्यं कुर्मः वयं वार्तां शृणुमः सा वस्तूनि क्रीणाति शिशवः उच्चैः रुदन्ति ते कार्यं कर्तुं शक्नुवन्ति वयं वृक्षारोहणं कुर्मः बालिके सङ्गीताभ्यासं कुरुतः शिक्षकः दण्डं गृह्णाति त्वं किमर्थं रोदनं करोषि जनाः पुष्पं क्रीणन्ति वयं संस्कृतपाठं शृणुमः छात्राः पुस्तकं ददति समीचीनं बहु उत्तमतया विविधानां धातूनां लट् लकारस्य रूपाणि उक्तवत्यः। इदानीम् असुधातोः विविधानि रूपाणि लिखामि सम्यक् अभ्यासं कुर्मः। अस्ति स्तः सन्ति असि स्थः स्थ अस्मि स्वः स्मः एवं रूपाणि सन्ति। एतेषां वाक्ये प्रयोगः कथं भवति? फलम् अस्ति फले स्तः फलानि सन्ति त्वं कृशः असि युवां कृशे स्थः यूयं कृशाः स्थ अहं स्थूलः अस्मि आवां स्थूलौ स्वः वयं स्थूलाः स्मः एवं रूपाणि तेषां प्रयोगश्च। इदानीं भवत्यः एतादृशानि वाक्यानि वदन्ति वा? अस्तु वदामः। समीचीनं भवती वदतु। अत्र फलम् अस्ति त्वं कृशा असि युवां कृशे स्थः यूयं कृशाः स्थ त्वं भोजनप्रियः असि अहं कक्षायाम् उपविष्टवती अस्मि ते गायकाः सन्ति वयं गुरुकुले स्मः त्वं बहु कुशलः शिक्षकः असि ऋषभौ गोष्ठे स्तः यूयं देशभक्ताः स्थ पुनः वदतु। यूयं देशभक्ताः स्थ युवां शूरौ स्तः युवां वृद्धे स्तः आवां कुशलिन्यौ स्वः वयं चतुराः स्मः। बहु उत्तमतया असुधातोः विविधानि वाक्यानि उक्तवत्यः। एकैकाम् उद्दिश्य एवं वाक्यं वदामि।
त्वं कृशा असि तदा भवती वदति अहं कृशा अस्मि इत्येवं प्रकारेण वाक्यानि वदन्तु। त्वं रम्या असि अहं रम्या अस्मि। त्वं सुन्दरी असि आम् अहं सुन्दरी अस्मि। त्वं हसन्मुखी असि अहं हसन्मुखी अस्मि। त्वं बुद्धिमती असि अहं बुद्धिमती अस्मि। त्वं स्थूला असि अहं स्थूला अस्मि। त्वं कक्ष्यायाम् असि अहं कक्ष्यायाम् अस्मि। त्वं मौनेन असि अहं मौनेन अस्मि। त्वं सन्तुष्टा असि अहं सन्तुष्टा अस्मि। त्वं मूर्खा असि अहं मूर्खा नास्मि। त्वं बुद्धिमती असि आम् अहं बुद्धिमती अस्मि। त्वं कुपिता असि अहं कुपिता नास्मि। त्वम् उन्नता असि अहम् उन्नता अस्मि। बहु समीचीनम्। अस्य धातोः बहु उत्तमानि वाक्यानि उक्तवत्यः। अस धातु के लट लकार का प्रयोग किस प्रकार करना है ये आपने अभी तक जान लिया है। दशकूपसमावापि दशकूपसमावापि दशवापि समो हृदः दशहृदसमः पुत्रः दशहृदसमः पुत्रः दशपुत्रसमो द्रुमः दशपुत्रसमो द्रुमः दशकूपसमावापि दशवापि समो हृदः दशहृदसमः पुत्रः दशपुत्रसमो द्रुमः दशपुत्रसमो द्रुमः। श्लोकस्य अर्थं वदामि। एतस्मिन् श्लोके पंच उपकारकाणां नाम स्मृतम् अस्ति। कूपः, वापी, ह्रदः, पुत्रः, वृक्षः। एकस्य अपेक्षया अन्यः अधिकतमः उपकारकः। प्रथमं वदति दशकूपसमा वापी, दशवापी समा ह्रदः, दश ह्रदसमः पुत्रः, दशपुत्रसमः द्रुमः। द्रुमः इत्युक्ते वृक्षः। एवं वृक्षः दशपुत्राणां समः अस्ति। द्रुमः अत्र प्रकृतिं संकेतयति। प्रकृतेः आद्यता एतस्मिन् श्लोके दत्ता अस्ति। सर्वैः प्रकृतेः रक्षणं करणीयम् इति। इस पद्य में पेड़ के महत्व के बारे में बताया गया है। एक वापी 10 कुओं के समान है, एक हृद 10 वापी के समान है, एक पुत्र 10 हृद के समान है, लेकिन एक पेड़ 10 पुत्रों के समान है। कहने का तात्पर्य ये है कि पेड़ मनुष्य के जीवन के लिए सर्वाधिक महत्वपूर्ण है।
अहम् इदानीम् एकां कथां वदामि। एकदा श्रावस्तीनगरे महत् दुर्भिक्षं सञ्जातं। दुर्भिक्षकारणतः बहवः मृताः। यासां मातॄणां लघुशिशवः आसन् तासां स्थितिः अत्यन्तं चिन्ताजनिका आसीत्। यतः तासां गृहस्य पुरुषाः सर्वे मृताः अभवन्। एतादृशं दुःखं सोढुम् अशक्तः भगवान् बुद्धः जनानां गोष्ठीम् आहूतवान्। गोष्ठ्यां धनिकाः दरिद्राः सर्वे सम्मिलिताः आसन्। भगवान् बुद्धः उक्तवान्, मातरः अत्यन्तं दुःखस्थितौ सन्ति। तासां शिशूनां जीवनमपि कष्टमस्ति। एतादृशसमये किं कर्तुं शक्यते इति भवन्तः सूचयन्तु। तदा धनिकाः उक्तवन्तः, अस्माकं सङ्घे धान्यं तु अस्त्येव, परन्तु धान्यम् एकवर्षपर्यन्तं पर्याप्तं भवेत्, परन्तु वृष्टिः आगामि वर्षे अपि भविष्यति इति निश्चयः नास्ति। एतत् कारणतः वयं धान्यं कस्मैचिदपि दातुं न शक्नुमः। एवमुक्त्वा ते शिरः अवनमय्य उपविष्टवन्तः। तदा सभातः काचित् 12 वर्षीया बालिका सुचेता नामिका उत्थाय उक्तवती, महोदय, भवान् माम् आज्ञापयतु, अहं तत् कार्यं करोमि। तदा भगवान् बुद्धः पृष्टवान्, बालिके, भवती तत् कार्यं कथं साधयति? तदा बालिका उक्तवती, भोः, यदा शिशवः एव मृताः भवन्ति तदा वयं किमपि कर्तुं न शक्नुमः। तदर्थम् उपायः चिन्तनीयः एव। अहम् एवं करोमि, यस्मिन् गृहे अग्निः ज्वलति तस्मिन् समये तद् गृहं गत्वा शिशूनां जीवनरक्षणाय अर्धरोटिकां पृच्छामि। यतः जनानां हृदयस्य कोणे करुणाभावः भवत्येव। ते यावन्तः वा कठोराः भवन्तु, हृदये कस्मिंश्चित् भागे करुणाभावः भवत्येव। तं भावं जागरयामि, शिशूनां कृते कथञ्चित् रोटिकासङ्ग्रहणं करोमि इति उक्तवती। तदा भगवान् बुद्धः उक्तवान्, भवती एतस्मिन् कार्ये यशस्विनी भवतु। जनानां दृष्ट्या भवती अत्यन्तं सम्पन्ना अस्ति इति भगवान् बुद्धः आशीर्वादं कृतवान्। सा सुचेता नामिका बालिका 1 वर्षपर्यन्तं व्रतं बहु सम्यक्तया आचरितवती। प्रतिगृहं गत्वा रोटिकां सम्पाद्य शिशूनां रक्षणं मातॄणां रक्षणं च कृतवती। अहो, कथमस्ति तस्याः हृदयं करुणापूर्णं। कथायाः अर्थः ज्ञातः खलु? धन्यवादः। नमो नमः। इसी के साथ ये पाठ समाप्त होता है। अगले पाठ में फिर मिलेंगे। तब तक के लिए धन्यवाद।